ओम मुनित्रयं नमस्कृत्य लोकैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणं पठन्तः स्मः। अत्रापि समासस्वरप्रकरणम् अस्माभिः पठ्यमानं वर्तते। तत्र गते पाठे सर्वादौ तावत् महान् व्रीह्यपराह्नगृष्टिश्वासजाबालभारभारतहैलिहिलरौरवप्रवृद्धेषु इति सूत्रं पठितं। महच्छब्दः प्रकृत्या व्रीह्यादिषु दशसु परेषु इति अस्य अर्थः दृष्टः। तत्र महाव्रीहिः, महापराह्नः, महागृष्टिः, महामहेश्वासः, महाहैलिहिलः इमानि उदाहरणानि दृष्टानि। ततः महच्छब्दोऽन्तोदात्तः इति तत्र तस्य पूर्वपदप्रकृतिस्वरनिर्णयार्थम् उणादिसूत्रं वर्तमाने पृषन् महत् इत्यादिना अन्तोदात्तता भवति इति मूले एव उक्तम्। ततः तत्र उक्तं सन्महत् इति प्रतिपदोक्तः एव अयं स्वरः नेह महतो व्रीहिर्महद्व्रीहिः। ततः अग्रिमं सूत्रं पठितं क्षुल्लकश्च वैश्वदेवे इति। चान्महान् क्षुल्लकवैश्वदेवं महावैश्वदेवम् इति उदाहरणद्वयं पठितं। ततश्च तत्र उक्तं क्षुधन् लातीति क्षुल्लः, तस्मात् अज्ञातादिषु केन्तः के अन्तोदात्तः इति स्वरपरिचयः अपि कारितः। ततः परं सूत्रं पठितम् उष्ट्रस्सादिवाम्योः इति। उष्ट्र इति शब्दः तत्र पूर्वपदप्रकृतिस्वरत्वं प्राप्नोति यदा सादि अपि च वामि एतत् शब्दद्वयम् उत्तरपदत्वेन परतः भवति तदा। ततः सूत्रं पठितं गौ सादसादिसारथिषु, सादादिषु परतः गोशब्दः यः अस्ति सः पूर्वपदप्रकृतिस्वरत्वं प्राप्नोति समासस्य इति प्रबाध्य, नाम समासस्य इति अन्तोदात्ततां प्रबाध्य। ततः सूत्रं पठितं कुरुगार्हपतरिक्तगुर्वस्सूतजरत्यश्लीलदृढरूपापारे वडवातैतिलकद्रुपण्यकम्बलोदासीभाराणाञ्च येषां सप्तानां समासानां दासीभारादेश्च पूर्वपदं प्रकृत्या कुरुगार्हपतम् उप्रत्ययान्तः कुरुः। अत्र वार्तिकं च एकं पठितं। वृजेरिति वाच्यं वृजिगार्हपतं वृजिराद्युदात्तः, रिक्तो गुरुः रिक्तगुरुः, रिक्ते विभाषा इति रिक्तशब्द आद्युदात्तः, असूता जरति असूतजरति, अश्लीलादृढरूपा अश्लीलदृढरूपा, अश्लीलशब्दो नै समासात् आद्युदात्तः, श्रीर्यस्यास्ति तच्छ्लीलं सिद्ध्मादित्वात् इलच कपिलकादित्वाल्लत्वं, पारे वडवेव पारे वडवा निपातनात् इवार्थे समासो विभक्तिलोपश्च, पारशब्दो घृतादित्वादन्तोदात्तः, तैतिलानां कद्रूः तैतिलकद्रूः, तितिलिनोपत्यं छात्रो वा इत्यण्णन्तः, पण्यशब्दो यदन्तत्वादाद्युदात्तः, पण्यकम्बलसंज्ञायामिति वक्तव्यम्। अन्यत्र
पणितव्ये कम्बले समासान्तोदात्तत्वमेव प्रतिपदोक्तसमासे कृत्याः इत्येष स्वरो विहितः दास्याभारो दासीभारः देवहूतिः यस्य तत्पुरुषस्य पूर्वपदप्रकृतिस्वरत्वमिष्यते न विशिष्य वचनं विहितं स सर्वोऽपि दासीभारादिषु द्रष्टव्यः सराये पुरन्ध्यां पुरं शरीरं धीयते अस्याम् इति कर्मण्यधिकरणे च इति किप्रत्ययः अलुप्छान्दसः नव्विषयस्य इति आद्युदात्तः पुरुषब्दः ततः सूत्रं पठितं चतुर्थी तदर्थे चतुर्थ्यन्तार्थाय यत् तद्वाचिन्युत्तरपदे चतुर्थ्यन्तं प्रकृत्या यूपायदारू अर्थे परे चतुर्थ्यन्तं प्रकृत्या देवार्थम् अर्थे इति सूत्रं पठितमिति ततः ते च तान्ते परे चतुर्थ्यन्तं प्रकृत्या ते च इति अस्य सूत्रस्य अर्थः मूले उक्तः गोहितमिति उदाहरणं च दृष्टं तदनन्तरं सूत्रं पठितं कर्मधारये निष्ठा तान्ते परे पूर्वं निष्ठान्तम् अनिष्ठान्तं प्रकृत्या भवति श्रेणीकृताः श्रेणिशब्दः आद्युदात्तः पूगकृताः पूगशब्दोऽन्तोदात्तः कर्मधारये किं श्रेण्या कृतं श्रेणीकृतम् अनिष्ठा किं कृताकृतम् इति तदनन्तरम् अहीने द्वितीया इति अग्रिमं सूत्रं पठितं पठ्यमानं च अस्ति अत्र अहीनवाचिनि समासे क्तान्ते परे द्वितीयान्तं प्रकृत्या इति तत्र सूत्रस्य अर्थः दृष्टः कष्टश्रितः ग्रामगतः कष्टशब्दोऽन्तोदात्तः ग्रामशब्दः नित्स्वरेण आद्युदात्तः इति भावः इति तत्र एतावन्ति सूत्राणि एतावन्तः विचाराः च पठिताः तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन् कृतमिति तेन नै विशिष्टेन नै इति समासः अनिष्ठेत्युच्यमाने इहैव स्यात् श्रेण्यादिसमासापेक्षया तेन नै विशिष्टेन नै इति समासस्य प्रतिपदोक्तत्वादिति हरदत्तः अहीने हीनं त्यक्तं हीनम् अर्थात् त्यक्तं न हीनम् अहीनम् अहीनवाचिनि समास इति पूर्वपदद्वारेण समासस्य अहीनवाचित्वं कष्टश्रित इति द्वितीयाश्रिता इति समासः कष्टशब्द इति तान्तात् ग्रामशब्द इति ग्रसेराच इति मन्प्रत्ययान्त आद्युदात्तः इति एतावत् पर्यन्तं व्याख्याभागं वयं गते पाठे पठितवन्तः अयम् अस्मत्क्रमे अष्टमः पाठः समासस्वरप्रकरणस्य प्रवृत्तः अभूत् अधुना तावत् अस्मत्क्रमे समासस्वरप्रकरणस्यास्य तत्र नवमः पाठः आरब्धः भवति तत्र तदेव अहीने इति सूत्रे दलकृत्यं यदुच्यमानं वर्तते तद्विषये आदाय पश्यामः अग्रे चर्चां कुर्मः अहीने किं कान्तारातीतः इति उच्यते अहीनवाचिनि समासे यदा कष्टश्रितः ग्रामगतः कान्तारम् अतीत कान्तारं नाम वनविशेषः तम् अतीतः कान्तारम् अतीत अत्र द्वितीयान्तमेव पूर्वपदं वर्तते परन्तु अहीनार्थः प्रकृते गम्यमानः नास्ति हीनं त्यक्तम् इति खलु उच्यते कान्तारम् अतीतम् इति यदि कथयामः तर्हि तु कान्तारस्य त्यागः जातः भवति खलु वा न वा कान्तारम् अतिक्राम्य वा अथवा ततः गतवान् वा अतः तत्र द्वितीयाश्रितातीत इत्यादिना तत्पुरुषसमासः भवति परन्तु प्रकृते तत्र पूर्वपदप्रकृतिस्वरत्वं न भवति परन्तु समासस्य इत्यनेन अन्तोदात्ततैव भवति इति भावः सम्यक् ततः
अग्रे वार्तिकम् अत्र वर्तते, अनुपसर्ग इति वक्तव्यम् इति वार्तिकं प्रति व्याख्याता इङ्गितं करोति। मूले वार्तिकं यदि पश्यामः तर्हि मूले वार्तिकं यदि पश्यामः तर्हि तत्र अनुपसर्ग इति वक्तव्यम् इत्येव वर्तते। नाम तत्र हीने द्वितीया इत्यत्र यः विषयः उच्यते तत्र इदमुच्यमानं वर्तते। व्याख्याता कथयति पश्यन्तु। सूत्रे अहीनग्रहणमपनीय अनुपसर्गग्रहणं कर्तव्यं व्यापकत्वादित्यर्थः। एवं खलु। अतः अहीने इति न वक्तव्यम्, अनुपसर्गे द्वितीया इति कथनीयम्। तर्हि किमुच्यते तत्र नेह सुखप्राप्तः। नाम वस्तुतः तर्हि तेन नाम प्रकृते परतः यत् पदं वर्तते तत् उपसर्गयुक्तं न स्यात् इति वक्तव्यमिति अभिप्रायः। अत्र पश्यन्तु, प्राप्त इत्यत्र प्र इति उपसर्गः अस्ति खलु। अतः एतादृशे प्र इति उपसर्गे परतः पूर्वपदप्रकृतिस्वरत्वं न भवति। एवं खलु। यथा उपसर्गः अत्र वर्तते, अतः अत्र समासंस्य इति अन्तोदात्त तथैव भवति इति भावः। व्याख्याता कथयति थाथेत्यस्य अपवादः इति। तथा च प्रत्युदाहरणे थाथादिस्वरः इति भावः। तर्हि सूत्रं पठिष्यते। थाथ घञ्तादिपितृकाणाम् अन्तोदात्तस्य अपवादः सः भवति। तत्र सूत्रार्थं यदि पश्यामः, थ अथ घञ्ता अच पित्र क इत्येवमन्तानाम् उत्तरपदानां गतिकारकोपदातपरेषाम् अन्तः उदात्तः भवति। एवं खलु। एतदन्तानां गतिकारकोपदातपरेषाम् अन्तोदात्तः भवति इति उच्यते। अतः सः अन्तोदात्तः अत्र प्रवर्तते। विशेषेण अस्य सूत्रस्य विषये ज्ञास्यते यदा वयम् एतत् सूत्रमग्रे पठिष्यामः। सूत्रमिदं पठनीयं वर्तते। व्याख्याता किं कथयति? तथा च प्रत्युदाहरणे धातादिस्वर इति भावः भवतु। नाम थाथ इत्यस्य अपवादोऽयम् इति उक्तं खलु। किम् एतद् वार्तिकं सम्यक्। नाम तेन प्राप्ता स्वरव्यवस्था सापि एतेन बाध्यते। तर्हि अन्ततः किम् आयातं? नाम समासस्य इत्यनेन अन्तोदात्ततैव अत्र भवति इति भावः। समीचीनम्। अस्तु, अग्रिमं सूत्रं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। तृतीया इति कथयति। तत्र मूले सूत्रं पश्यामश्चेत् तृतीया कर्मणि इति भवति। तृतीया इति प्रथमाविभक्तेः एकवचनान्तं भवति। कर्मणि इति सप्तमीविभक्तेः एकवचनान्तं पदं भवति। ते च इत्यस्मात् ते इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। मूले पश्यामश्चेत् कर्मवाचके क्तान्ते परे तादृशं क्तान्तं पदं परतः भवेत् यस्य कर्मवाचकत्वं स्यात्। तृतीयान्तं प्रकृत्या, नाम तृतीयान्तं यद्भवति तत् प्रकृत्या भवति इति। सम्यक्। तर्हि तत्र उदाह्रियते किं? त्वोतासः, त्वया ऊता रक्षिताः, त्वोतासः प्रत्ययोत्तरपदयोश्च इति मपर्यन्तस्य त्वादेशे दकारलोपश्छान्दसः। एवं खलु। क्व त्व इत्यत्र अवतेक्तः ऊता इत्येतस्य सिद्धिं प्रदर्शयन् अस्ति। अवतेक्तः नाम अवधातोः क्तप्रत्ययः ज्वरत्वरस्त्रिव्यविमामवधायाश्च पूर्वं पठितं खलु। इति ऊठ् एते धत्यूट्सु इति वृद्धेः इडागमस्य चाभावश्छान्दसः। तदन्ताज्जसः
आज्यसेर्लुकु नाम वस्तुतः त्वोतः त्वोत इति भवति खलु त्वोत इति शब्दः अत्र समस्तपदं त्वोत इति अत्र सिद्धं भवति वा न वा कथयति तदन्ताज्जसः आज्यसेर्लुक् इति असुगागमः एषापि व्यवस्था पूर्वं पठिता वर्तते तर्हि त्वोत इति जायते तत्र अपि च प्रकृते पूर्वपदं तृतीयान्तं वर्तते परतः कर्मवाचकं कृतान्तं वर्तते इति कृत्वा तदेव अत्र एकादेशोऽपि जातः अस्ति खलु गुण एकादेशः अतः अग्रे कथयति किं पूर्वपदप्रकृतिस्वरे कृते एकादेश उदात्तेन उदात्तः इति स्वरितप्रचयः स्वरितप्रचयोऽपि अत्र भवति इति भावः सम्यक् इति विशिष्टा काचित् व्यवस्था अग्रिमम् उदाहरणं पश्यामः रुद्रहतः एवं खलु तत्र ततः तत्र मूले अग्रिम उदाहरणानन्तरं कथयति रुद्रो रगन्तः रोदेरनिलुक् इति विहितः क्व तत्र उणादिषु रकप्रत्ययान्तः वर्तते रगन्तता यदि वर्तते तर्हि किदन्तत्वम् अस्य शब्दस्य रुद्र इत्येतस्य भवति ततः कितः इत्यनेन अस्य अन्तोदात्तता भवति ततः प्रकृते पूर्वपदप्रकृतिस्वरः नाम समासस्येति अन्तोदात्तस्वरः प्राप्तः परन्तु तत्र तृतीया कर्मणि इत्यनेन पूर्वपदप्रकृतिस्वरः एव भवति परतः विद्यमानं पदं च तत्र कर्मणि विहितं वर्तते क्तान्तम् इति कृत्वा प्रकृते समासः भवति अतः तत्र रुद्रेण हत इति विग्रहे प्रकृते तदेव पूर्वपदप्रकृतिस्वरः भवति रेफात् परतः विद्यमानः उकारः उदात्तः क्षन्तव्यः द्र इत्यत्र विद्यमानः अकारः उदात्तः ततः शेषनिघातः ततः उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयः महाराजहतः महाराजेन हतः महाराजहतः व्याख्याता कथयति राजाः सखिभ्यश्टचिति टजन्तः महाराजशब्दः अन्तोदात्तः यतः टच् अस्ति चेत् सः चित् अस्ति इति कृत्वा चिदन्तत्वम् अस्य शब्दस्य सम्पद्यते चिदन्तत्वम् अस्ति इति कृत्वा अन्तोदात्तता प्रकृते भवति इति भावः अतः महाराज इति शब्दे यः जकारात् परतः विद्यमानः अकारः वर्तते सः उदात्तः भवति ततः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति स्वरव्यवस्था यथा यथम् अत्र अवगन्तव्या सम्यक् ततः कर्मणि किं रथेन यातः रथयातः इत्यस्ति प्रकृते व्याख्याता कथयति रथेन यात इति गत्यर्थकत्वात् कर्तरिक्तः गत्यर्था कर्मकश्लिषशीनस्था सदसजनरुहजीरितिभ्यश्च तेन सूत्रेण प्रकृते परतः यात इत्येतस्मिन् पदे कर्तरिक्तप्रत्ययः वर्तते न तु कर्मणि वर्तते इति भावः अतः प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति अपि तु समासस्य इति समासान्तोदात्तता एव भवति इति भावः समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति इदानीम् अग्रिमं सूत्रं पठामः पूर्वम् अस्माभिः असकृत् इदं सूत्रं पठितं वर्तते तत् नाम श्रुतं वर्तते परन्तु तत् पठ्यते तु अधुना गतिरनन्तरः इत्यस्ति तत्र गतिः इति प्रथमा विभक्तेः एकवचनान्तं भवति अनन्तरः इति अपि प्रथमा विभक्तेः एकवचनान्तं भवति तत्र क्ते च इत्यतः क्ते इति लभ्यते बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इत्येतच्च लभ्यते समीचीनम् ततः अत्र सूत्रार्थः
द्रष्टव्यः। कर्मार्थे क्तान्ते परे, एवं खलु। नाम प्रकृते ते च इत्यतः ते इति आयातं कर्मार्थे इति यदि उच्यते तर्हि तृतीया कर्मणि इत्यतः कर्मणि इत्येतस्यापि अनुवर्तनम् अवगन्तव्यं। कर्मार्थे क्तान्ते परे अव्यवहितः गतिः प्रकृत्या। सम्यक्। नाम तस्मात् पूर्वम् अव्यवहितः गतिः गतिसंज्ञकः भवेत्, तस्य प्रकृतिस्वरत्वं भवति। सम्यक् इत्यस्ति। थाथ इत्यस्यापवादः तच्चग्रे पठिष्यते इत्युक्तमेव खलु। एतदन्तानां गतिकारकोपपदात् परेषाम् उदात्तः इति खलु उच्यते। तन्न भवति इति भावः। किमुदाह्रियते? पुरोहितम् इत्यस्ति। तत्र कथयति व्याख्याता, पूर्वाधरावराणामसि पुरधवश्चैषाम् इति असि प्रत्ययान्तः प्रत्ययस्वरेण अन्तोदात्तः पुरःशब्दः। सम्यक्। अत्र समासान्तोदात्तत्वम् अव्ययपूर्वपदप्रकृतिस्वरः कृत्स्वरः थाथादिस्वरे इत्येतेषु प्राप्तेषु अव्ययपूर्वपदप्रकृतिस्वरः कृतस्वरः थाथादिस्वरः च प्राप्तः। वस्तुतः पङ्क्तिः इत्थं लेखनीया ग्रन्थकारेण, यत् अव्ययपूर्वपदप्रकृतिस्वरे कृतस्वरे थाथादिस्वरे च प्राप्ते। तर्हि तथा चेत् अत्र इत्येतेषु इति लिखति चेत् तर्हि थाथादिस्वरः इति वक्तव्यं। तेन सम्यगेव। एकत्रैव किञ्चित् तत्र अन्यथा जातं वर्तते। अव्ययपूर्वपदप्रकृतिस्वरः कृत्स्वरः थाथादिस्वरः इत्येतेषु प्राप्तेषु पूर्वपदप्रकृतिस्वरः भवति इति। मूले तु किमुक्तम्? थाथ इत्यस्य अपवादोऽयं नैव, थाथ इत्यस्य अपवादः इत्येव उक्तं। सम्यक्। आम्, अत्र अग्रे कश्चन महान् विचारः व्याख्यायां क्रियमाणः वर्तते। तमपि विचारं पठिष्यामः। ततः पूर्वं पुरोहित इति, तर्हि पुरस् इत्यस्य गतिसंज्ञा भवति, एवं किल। अतः अपि च परतः कर्मार्थे क्तप्रत्ययः धाधातोः विहितः वर्तते। हितम् इत्यत्र दधातेर्हिः इत्यनेन हित्वं च तत्र भवति। सम्यक्। अतः प्रकृते पूर्वपदप्रकृतिस्वरः एव भवति। पुरस् इत्यत्र रेफात् परतः यः तत्र ओकारः गुणादिना लब्धः वर्तते तस्य उदात्तता भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जं। ततः तत्र उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति च यथा यथं प्रवर्तते। सम्यक्। अग्रे किं कथयति? दलकृत्यविचारः क्रियमाणः अस्ति व्याख्यात्रा। प्रत्युदाहरणे अत्र शेखरेपि महान् विचारः दृश्यते। तत्र अनन्तरः किम् इति कथयति खलु। अभ्युद्धृतः इति कथयति। तत्र कथयति, इह हृतशब्दस्य उच्छब्देन समासे पुरोहितम् इत्यत्र इव गतिस्वरेण आद्युदात्तः। समीचीनं। तर्हि अभि इत्येतस्य तत्र आद्युदात्तता भवति खलु। न पूर्वपदप्रकृतिस्वरत्वं भवति। ततः अत्रैव न इदानीं परतः
कर्मणि प्रत्ययः वर्तते उद्धृत इत्यत्र हृधातोः क्षन्तव्यः सत्यं हृत् इत्यत्र हृधातोः क्तप्रत्ययः कर्मणि क्तप्रत्ययः वर्तते सम्यक्। अतः पुरोहितमित्यत्र इव गतिस्वरेण आद्युदात्तः अभि इति इत्येतस्य क्षन्तव्यम् उद् इत्येतस्य गतित्वं भवति खलु गतिसंज्ञा अस्ति एव उपसर्गाः क्रियायोगे गतिश्च आद्युदात्तः उद्धृतशब्दः तस्य पुनः अभिशब्देन समासः नाम इदानीं पूर्वम् उद् हृत् अनयोः समासः आसीत् तदनन्तरम् अभि इत्यनेन सह अभि इत्यस्य उद्धृत इत्यनेन सह समासो भवति। तस्य कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषया उद्धृतशब्दः क्तान्तः उत्तरपदं सम्यक्। एवं समासान्तोदात्तत्वे प्राप्ते तद्बाधका व्ययपूर्वपदप्रवृत्तिस्वरत्वे तदपवादे कृत्स्वरे तदपवादस्य धाथादिस्वरः प्राप्तः तम् अपोह्य अभेः अयं स्वरः स्यात् सः अनन्तरग्रहणेन वार्यते इति। नाम न भवति कुतः न भवति यतः उद् इत्यनेन व्यवधानम् अस्ति इति कृत्वा अभि इत्येतस्य तत्र अभि इत्यत्र पूर्वपदप्रवृत्तिस्वरत्वेन तत्र निर्णयः न भवति यतः क्तान्तं यद् वर्तते परतः हृत् इति अपि च अभि इति यद् वर्तते अनयोः द्वयोः मध्ये उद् इत्यनेन तत्र निवारणं भवति सम्यक्। यथा अनन्तरत्वं न भवति मध्ये उद् इत्यनेन तत्र व्यवधानं कृतं वर्तते इति कृत्वा एव तत्र अनन्तरः इत्युक्तम्। अतः अभि इत्यत्र विद्यमानस्वरमादाय स्वरत्वं न उच्यते परन्तु उद् हृत् इत्यत्र तु पूर्वपदप्रवृत्तिस्वरत्वं भवत्येव यतः उद् हृत् इत्यनयोः तत्र मध्ये यः कोऽपि तत्र केनापि व्यवधानं न कृतं वर्तते। अतः अभ्युद्धृतः इत्यत्र तु समासान्तोदात्तता एव मन्तव्या प्रकृते पूर्वपदप्रवृत्तिस्वरत्वं तु न भवति एवं खलु। उद्धृत इति एतावति भागे तु भवति यदि पृथक्तया तत्पदम् उच्यते परन्तु पृथक्तया न अत्र तु अस्माभिः अभ्युद्धृत इति समग्रे पदे विचारः खलु क्रियमाणः वर्तते सम्यक्। अत्र व्याख्याता कांश्चन विशेषान् कथयन् अस्ति इतोपि उद्ग्रन्थस्थान् विशेषान् कथयन् अस्ति तान् विशेषान् अपि शृणुमः। किं कथयति ननु अन्तरग्रहणेन अपि असौ दुर्वारः कुतः कृतग्रहणपरिभाषया उद्धृतशब्दस्य तान्तत्वे अभेः तत् आनन्तर्यसत्वात् इति चेन्मैवं तथा न वक्तव्यं कुतः अनन्तरग्रहणसामर्थ्याद्धि धातोः अनन्तरा गतिः आश्रीयते अभिश्चन तथा एवं खलु। अग्रे कथयति नन्वेवं मा भूदभेः स्वरः इष्टसिद्धिस्तु कथम् अभ्युद्धृतशब्दे हि उच्छब्दस्य स्वरः इष्यते संसृष्टं धनम् उभयं समाकृतम् इति मन्त्रे समाकृतशब्दे आनः स्वरदर्शनात् मम एषा व्यवस्था अस्ति न चासौ प्रकृतसूत्रेण सिद्ध्यति प्रथमसमासे तत्प्रवृत्तावपि द्वितीयसमासे धाथादिस्वरस्य प्राप्तेरुक्तत्वात् न च तं बाधित्वा गतिस्वरः प्रवर्तते इति वाच्यं द्वितीयासमासे उदः पूर्वपदत्वाभावात् अत्रोच्यते धातोरनन्तरः इति व्याख्यानादेव पूर्वपदत्वं विनापि स्वरोऽयं प्रवर्तते न हि प्रकृतिभूतं धातुं प्रति पूर्वपदत्वं गतेः सम्भवति तस्मात् अभ्युद्धृतं समासकृतमिति तावत् सुस्थम् इति पूर्वोत्तरपक्षादिभिः अत्र विचारान्तराणि अपि कृतानि वर्तन्ते। यथामति यथा यथम् उत्सर्गापवादव्यवस्थामत्र अवगत्य युक्त्या एषा व्याख्या अपि अवगन्तुं शक्येत नास्ति क्लेशः इति अहं चिन्तयामि। अग्रे कथयति
ननु दूरादागत इत्यादौ अग्रे काचित् पङ्क्तिः अस्ति खलु मूले तदर्थम् अवतरणिकां निबध्नन् अस्ति व्याख्याता। ननु दूरादागतौ आगतः इत्यादौ कारकपूर्वपदेऽपि गतिस्वरः स्यात्। एवं खलु इष्यते तु थाथादिस्वरः अत आह कारकपूर्वेति। कारकपूर्वपदस्य तु सतिशिष्टस्य थाथादिस्वरः अयं भावः व्याख्याता कथयति। अनन्तरशब्दः अयम् अनन्तरम् अपेक्ष्य प्रवर्तते। सम्यक्, नाम अव्यवहितम् अपेक्ष्य प्रवर्तते। तत्र च अनन्तरः गतिः इत्युक्ते अनन्तरोऽपि सन्निधानात् अतिरेव प्रतीयते। स्थानात् अतिरेव गतिरेव वा इति। सत्यम्, अत्र पाठः किञ्चित् भ्रष्टः जातः अस्ति। स्थानाद् गतिरेव इत्येव तत्र उच्यते। समीचीनं। ततः तदेव कथयति अग्रे। ततश्च अपूर्वपदार्थमपि अनन्तरग्रहणं गतिद्वयसमवधाने एव अनन्तरस्य प्रकृतिस्वरत्वं प्रापयति इति दूरादागतादौ न दोषः इति। अथवा कारकाद्दत्तश्रुतयोः इति सूत्रे कारकादिति योगो विभज्यते। क्तग्रहणं गतिग्रहणं चानुवर्तते। कारकात् परं क्तान्तं सगतिकम् उत्तरपदम् अन्तोदात्तं स्यादित्यर्थः। तत्र दूराद्गत इत्यादौ धाधादिसूत्रेणैव सिद्धत्वात् दूरादागत इत्यादौ गतिरनन्तरः इत्यस्य बाधनार्थमेव इदं सूत्रम् इति दिक् इति व्याख्यातुः आशयः प्रकृते मूलमादाय अवगतः चेत् वरम्, अन्यथा एतावत्तु अवगन्तुं शक्यते एव। नाम यदि कर्मणि क्तान्तं पदं परतः वर्तते, ततः पूर्वं गतिसंज्ञकः वर्तते, ततः अपि पूर्वं कारकान्तं यत्किञ्चित् पदं यदि वर्तते, तदा प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरत्वं न भवति, परन्तु तत्र थाथादिस्वरः एव भवति इति भावः। सम्यक्, थाथादिस्वरेण अन्तोदात्तता एव अत्र लब्धा भवति। तस्मात् शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यादि शेषनिघातः तत्र प्रवर्तते इति भावः। इतोपि सरलतया अत्र सामान्यतया अवगन्तव्यमिति अस्ति चेत् तदेव प्रकृते दूरादागतः इत्यत्र दूरात् आगतः अपि च गत इति अनयोः द्वयोः तत्र नाम तत्र अव्यवहितत्वं वर्तते किल। अपि च प्रकृते वस्तुतः अस्याः पङ्क्तेः पूर्णतया अवगमनाय व्याख्यात्रा एतावता यद्विवेचनं पूर्वं कृतं तत्र अभ्युद्धृतं समाकृतं इत्यत्र संसृष्टं धनमुभयं समाकृतम् इत्यादिषु यथा तत्र स्वरचर्चा कृता, तत्र सः सर्वोपि विचारः नाम शृङ्खला काचित् वर्तते। शृङ्खलारूपेण अत्र यावत् अवगत्य ततः परमेव अग्रिमः विषयः अत्र विशेषेण स्पष्टतां गच्छेत्। अतः तदेव अत्र उक्तं खलु, तत्र कारकपूर्वेति इत्यतः पूर्वम् उक्तवान् खलु व्याख्याता, न हि प्रकृतिभूतं धातुस्वरं प्रति पूर्वपदत्वं गतेः सम्भवति, तस्मात् अभ्युद्धृतं समाकृतं तावत् सुस्थं। सम्यक्, नाम ततः अपि पूर्वमुक्तवान् खलु, नाम तत्र अभ्युद्धृतशब्दे हि उच्छब्दस्य स्वरः इष्यते। कथं तद् उच्यते, नाम संसृष्टं धनमुभयं समाकृतमिति मन्त्रे समाकृतशब्दे आङ्ः स्वरदर्शनात् तद्वत् अत्रापि इति। ततः पुनः अग्रे पठामः। न चासौ प्रकृतसूत्रेण सिद्ध्यति, कुतः प्रथमसमासे तत्प्रवृत्तावपि
प्रथमसमासः नाम उदहृत् इत्यनयोः समासे। द्वितीयासमासे थाथादिस्वरेण प्राप्तेरुक्तत्वात् न च तं बाधित्वा गतिस्वरः प्रवर्तते वाच्यं। द्वितीयासमासे उदः पूर्वपदत्वाभावात्, उदः पूर्वपदत्वाभावात्, तदा तु तस्य नाम उदः पूर्वपदत्वं न भवति खलु, अभि इत्येतस्य पूर्वपदत्वं भवति तदा। अत्रोच्यते, कथयति अग्रे उक्तवान्, धातोः अनन्तर इति व्याख्यानादेव पूर्वपदत्वं विनापि स्वरोऽयं प्रवर्तते। नाम पूर्वपदत्वं यदि नास्ति, पूर्वपदं भिन्नं पूर्वपदत्वं भिन्नं, तद् विनापि अत्र नाम उद् इत्येतस्य पूर्वपदत्वं नास्ति चेदपि अयं स्वरः प्रवर्तते। किं धातोः अनन्तरः इत्येवं रीत्या व्याख्यानं यदा क्रियते तदा न हि तत्प्रकृतिभूतं धातुं प्रति पूर्वपदत्वं गतेः सम्भवति। एवं खलु, यतः ततः अपि पूर्वम् अभि इति अस्ति एव खलु। तस्मात् अभ्युद्धृतं समाकृतम् इति तावत् सुस्थं। नाम अत्र उद् आ इत्यनयोः स्वरः भवत्येव इति भावः। सम्यक्। ततः अग्रे गच्छति, ननु दूरादागतः, एतावता व्याख्याविषयः ईषद् यदि गृहीतः तदापि अग्रे अवगन्तुं शक्यते, अन्यथा अत्र किञ्चित् वक्रः विषयः अस्ति। अस्तु, कथयति, ननु दूरादागतः इत्यादौ कारकपूर्वपदेपि गतिस्वरः स्यात्। एवं खलु, तत्र दूरात् आगतः, दूरात् आ इत्यस्य गतिस्वरः स्यात् इति भावः। इष्यते तु थाथादिस्वरः, थाथादिस्वरः नाम अन्तोदात्तता अस्ति, तेन विधीयते। अत आह कारकपूर्वे इति, नाम कारकपूर्वतस्य तु सतिशिष्टथाथादिस्वर एव दूरादागतः, कुतः तद् विवृणोति। अतः इदं विवरणं द्रष्टव्यम्। अनन्तरशब्दोऽयम् अनन्तरम् अपेक्ष्य प्रवर्तते। तत्र च अनन्तरः गतिः इत्युक्ते अनन्तरोऽपि सन्निधानात् गतिरेव प्रतीयते। सम्यक्। ततश्च अपूर्वपदार्थम् अपि अनन्तरग्रहणं गतिद्वयसमवधाने एव अनन्तरस्य प्रकृतिस्वरत्वं प्रापयति इति दूरादागतौ इति न दोषः। परन्तु अभ्युद्धृत इत्यत्र सत्यम्, अभ्युद्धृत इत्यत्र गतिद्वयमस्ति, अभि उद्, अपि च वैदिकः प्रयोगः समाकृतं सम आ, सत्यं सत्यं, तत्रापि गतिद्वयव्यवधाने एव प्रवर्तते इति भावः। दूरादागतौ इत्यत्र तु गतिद्वयं नास्ति, तत्र तु दूरात् इति कारकं वर्तते, आ इति एकः अपरः गतिसंज्ञकः वर्तते। अथवा प्रकारान्तरेण अपि साध्यते। तत्र किं कारकात् दतश्रुतयोः इति सूत्रे कारकात् इति योगो विभज्यते, क्तग्रहणं गतिग्रहणं च अनुवर्तते, कारकात् परं क्तान्तं सगतिकम् उत्तरपदम् अन्तोदात्तं स्यात् इति अर्थः तत्र स्वीक्रियते। तत्र दूरादगत इत्यादौ थाथादिस्वरेण सिद्धत्वात् दूरादागत इत्यादौ गतिरनन्तरः इत्यस्य बाधनार्थमेव इदं सूत्रमिति दिक्। एवं चिन्तनस्य तु अस्मिन् विचारे अपेक्षा अस्ति एव। मूलपङ्क्तिः यदि अवगन्तव्या तर्हि कारकपूर्वेति व्याख्यात्र तत्र ननु इत्येवं रीत्या यद् विवरणम् आरब्धं ततः प्राक्तनं विवरणमपि तत्र अनुस्यूततया शृङ्खलारूपेण सर्वमपि विवरणं तत्र अवधानेन श्रोतव्यम्। सम्यक्। इति विशेषः गतिरनन्तरः इति सूत्रगतः भवति। सूक्ष्माः विचाराः अत्र सन्ति, पुनः पुनः चिन्तनेन नूनमेव बुद्ध्यारूढाः इमे विचाराः कर्तुं शक्यन्ते। अस्तु, व्याख्याता कथयति दूरादागतः, उदाहरणे इतोपि कथयन्नस्ति, किं स्तोकान्तिक इति समासः पञ्चम्या स्तोकादिभ्येत्यलुक्, नाम लुक् न भवति इति भावः। अस्तु, इदानीम् अग्रिमं सूत्रं वयं पठामः। व्याख्याता तु तत्र उदाहरणेषु चर्चां कुर्वन्नस्ति, वयं सूत्रमादौ पठामः, तस्य अर्थं जानीमः, ततः उदाहरणेषु प्रविशामः। सूत्रं भवति तादौ च निति कृत्यतौ इति भवति। तत्र तादौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। च अव्ययम् अस्ति, नीति इत्यपि सप्तमी विभक्तेः एकवचनान्तं वर्तते। कृत्यतौ
अत्र वस्तुतः कृति इति एकं पदं भवति, सप्तम्यन्तम् अतौ इति अपरं पदं, नाम अन्तिमं पदं भवति, सप्तमी विभक्तेः एकवचनान्तम्। त आदिः यस्य सः तादिः, तस्मिन् तादौ, न इत् नित् तस्मिन् नीति, एवं खलु। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति अनुवर्तते। समीचीनं। ततः सूत्रार्थः द्रष्टव्यः। किं कथयति ग्रन्थकारः? मूले पश्यामश्चेत् तकारादौ नीति तु शब्दवर्जिते कृति, खलु अतौ इत्युक्तं खलु। तकारादौ नीति नाम तकारादिः अपेक्षितः, नित् च अपेक्षितः, न इत् यस्य सः इति च वयं जानीमः। तु शब्दवर्जिते कृति नाम तु शब्दवर्जितः च सः भवेत्, कृतसंज्ञकः भवेत् परे, तादृशे परे। अनन्तरः गतिः प्रकृत्या, अनन्तरः गतिसंज्ञकः यः वर्तते सः प्रकृत्या तिष्ठति। सम्यक्। उदाहरणं पश्यामः। अग्नेरायो नृतमस्य प्रभूतौ इति वर्तते। अत्र व्याख्याता कथयति प्रभूताविति क्तिन्नयम्। तर्हि तत्र पश्यन्तु, सर्वाणि निमित्तानि वर्तन्ते वा न वा? तकारादौ निति नाम प्र इति पूर्वपदं वर्तते, भूत इति परतः उत्तरपदत्वं भजते। तत्र क्षन्तवक्ता इति न, क्ति क्ति प्रभूति इत्येतस्य सप्तमीविभक्तेः एकवचने इदं वर्तते, प्रभूतौ। तर्हि प्रभूति तकारादौ निति तुशब्दे वर्जिते कृति, अयं तुशब्दोऽपि न वर्तते। कृति कृदन्तता च अस्य वर्तते, क्तिन् कृदन्ततां भजते। अनन्तरः गतिः प्रकृत्या। तर्हि ततः पूर्वं गतिसंज्ञकः कः वर्तते? प्रा, एवं खलु। प्रकृत्या भवति नाम पूर्वपदप्रकृतिस्वरत्वं प्रकृते भवति इति भावः। वा न वा? अभिवर्जाः उपसर्गाः तत्र उदात्ताः भवन्ति इत्युक्तं खलु। अतः प्रकृते प्र इत्यत्र विद्यमानः स्वरः उदात्तः भवति, ततः शेषनिघातः भवति। उदात्तादनुदात्तस्य तत्र किम् उदात्तादनुदात्तस्य स्वरितः एवं स्वरितविधानं भवति, ततः प्रचयः स्वरितात् संहितायाम् अनुदात्तानाम् इति। अग्रे किमस्ति? संगतिङ्गोः इत्यस्ति। अत्रापि सं गतिसंज्ञकं वर्तते, गम् धातोः क्तिन् प्रत्ययः विहितः वर्तते। सर्वाणि निमित्तानि तत्र वर्तन्ते, नित्वं तस्य क्तिनः भवति, वर्जं च अस्ति। अतः प्रकृते प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः भवति। समासस्य इति अन्तोदात्तता प्राप्ता भवति, अथवा अन्यः यः कोऽपि स्वरः अत्र प्राप्तः भवति सः न भवति, परन्तु पूर्वपदप्रकृतिस्वरत्वमेव प्रकृते भवति इति। सम्यक्। तथा चेत् तदेव सम् इत्यत्र विद्यमानः स्वरः उदात्तः, ततश्च शेषनिघातः, अनुदात्तं पदमेकवर्जम्, उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति च भवति। कृत्स्वरापवादः इति कथयति। तत्र गतिकारकोपपदात् कृत् इत्यनेन यः कृत्स्वरः प्राप्तः भवति तस्यायम् अपवादो भवति, तादौ च निति कृत्यतौ इति। कृत्स्वर गतिकारकोपपदात् कृत् इत्यनेन किमुच्यते? एभ्यः अथवा गतिकारकोपपदात् कृदन्तं प्रकृतिस्वरं स्यात् तत्पुरुषे इत्युच्यते। तस्यायमपवादः इति भावः। तच्च सूत्रं
कौमुद्याम् अग्रे पठिष्यते। सम्यक्, अस्तु। जल्पाक इति मूले तादौ किं जल्पाकः जल्पभिक्षकुट्टलुण्टवृणशाकन्। जल्प इत्यस्मात् शाकन् इति प्रत्ययः अस्ति, नित् अस्ति, सर्वमस्ति, यदपेक्षितं तत् सर्वमस्ति, परन्तु तादित्वं नास्ति, तकारादित्वं नास्ति, तकारादित्वं नास्ति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, परन्तु नाम प्रकृते गतिस्वरः न भवति, नाम गतिः प्रकृतिभावं न प्राप्नोति, अपि तु समासस्य इति अन्तोदात्ततैव भवति इति भावः। गतिकारकोपदात् कृत् इत्यनेन सूत्रेण स्वरः एव, कृदन्तस्य प्रकृतिस्वरः एव अत्र भवति। जल्पाक इत्यत्र शाकन् प्रत्ययान्तता वर्तते खलु, अतः नित्वात् तत्र आद्युदात्तत्वम् आसीत्, परन्तु जकारात् परतः विद्यमानः प्रकृतेः अकारः वर्तते, सः उदात्तः एव भवति। ततः शेषनिघातादिव्यवस्था प्रचयः च अत्र प्रवर्तते, स्वरितः प्रचयः च। निति किं प्रकर्ता, सम्यक्। कृधातो प्र इति गतिसंज्ञकः वर्तते, ततः कृधातोः तत्र त्रिच् प्रत्ययः, त्रिच् तादिः तु अस्ति, परन्तु नित् नास्ति, अतः चितः इत्यनेन तत्र अन्तोदात्तता भवति, ततः समासस्य इत्यनेन अन्ततः अन्तोदात्तता एव भवति। गतिसंज्ञकः अत्र प्रकृतिभावं न प्राप्नोति, प्र इति गतिसंज्ञके विद्यमानः अच प्रकृतिभावं न प्राप्नोति इति भावः। सम्यक्, मूले स्पष्टमुक्तं त्रिजन्तः। अतौ किम् आगन्तुः इति, न तौ अतौ एवं खलु कथयति तत्र व्याख्याता। शीतनिगमे व्यधिधाय कृषिभ्यस्तुन् आमादिकं सूत्रं खलु, अतः तत्र परतः आगन्तु तुन् प्रत्ययः, सः नित् अपि वर्तते, तादिः अपि वर्तते, सर्वाणि निमित्तानि यानि अपेक्षितानि तानि सर्वाणि सन्ति। यदि अतौ इति न उच्येत तर्हि प्रकृते अपि गतिः तत्र प्रकृतिभावं प्राप्नुयात्, परन्तु तथा न भवति, अतः समासस्य इत्यनेन अन्तोदात्ततैव भवति, ततः शेषनिघातः भवति। समीचीनम् इति अत्र अवगन्तव्यम्। व्याख्याता अत्र कांश्चन विशेषान् कथयन् अस्ति, तान् एकवारं शृणुमः, तत् श्रुत्वैव अग्रिमसूत्रे प्रविशामः। कथयति, ननु कृतीति व्यर्थं, तथा हि कृत्यतौ इत्युक्तं खलु, तद् दलम् आदाय अत्र विचारः क्रियमाणः वर्तते। कृति इति किम् इति इदं दलकृत्यं मूले न दर्शितं वर्तते, अतः व्याख्याता तत्र चर्चां करोति। कृतीति व्यर्थं कुतः, तथा हि गतेः अयं स्वरो विधीयते, गतिसंज्ञा तु धातुम् आक्षिपति, स च प्रत्ययविशिष्टः एव प्रयोगार्हः। धातोश्च द्वये प्रत्ययाः तिङः कृतश्च, तत्र तिङन्ते पूर्वपदत्वासम्भवात् कृदन्तः एव भविष्यति चेत् सत्यं, नाम अतः एवं कृदर्थः अत्र स्वयमेव लभ्यमानः वर्तते युक्त्या। अतः कृतीति पदं कुतः इति चेत् सत्यं कथयति, कृतग्रहणं कृतसंज्ञाप्रवृत्तिकालोपलक्षणार्थं। कृतग्रहणं कुतः, कृतसंज्ञाप्रवृत्तिकालोपलक्षणार्थं, तेन कृदुपदेशे तादित्वलाभात् प्रलपितेत्यादि सिद्ध्यति। अग्रे पश्यन्तु, अग्रिमपङ्क्त्या अत्र पूर्णतया स्पष्टता भवति। स्वरप्रवृत्तिवेलायां तादित्वाभावेपि पूर्वं तत्सत्त्वात्। पुनः पश्यन्तु गतपङ्क्तिं, कृतग्रहणं कृतसंज्ञाप्रवृत्तिकालोपलक्षणार्थं, तेन कृदुपदेशे
तादित्वलाभात् प्रलपिता प्रलपित इत्यादयः प्रयोगः सिद्ध्यति स्वरप्रवृत्तिवेलायां तादित्वाभावेऽपि पूर्वं तत्सत्त्वात् ततः पूर्वं तस्य सत्त्वं भवत्येव इति आदिग्रहणं शक्यं कर्तुं यस्मिन् विधिः इत्येव सिद्धेः यस्मिन् विधिस्तदादावल्ग्रहणे इत्यनेन अतः कृतग्रहणं किमर्थं कृतं वर्तते इति शेखरस्थः विशिष्टः विचारः अत्र कृतः अस्ति वा इति द्रष्टव्यम्। शेखरे न दृश्यते प्रायः स्वतन्त्रः विचारः अपि भवितुमर्हति भाष्यस्थोपि भवितुमर्हति अथवा ग्रन्थान्तरादपि अयं विचारः स्वीकृतः भवितुमर्हति। अस्तु तर्हि मूलातिरिक्तः अयं विचारः यः कृतः सः यथामति अस्माभिः अवगतः श्रुतश्च। इदानीम् अग्रिमं सूत्रं वयं पठामः। व्याख्याता इङ्गितं करोति तवैचा मूले सूत्रं दृश्यते तवैचान्तश्च युगपत् इति। तवै इति लुप्त प्रथमाकं पदं भवति। च इति अव्ययम् अन्तः इति प्रथमान्तं युगपत् इत्यपि अव्ययं गतिरनन्तरः इति सूत्रम् अनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सम्यक् व्याख्याता अग्रे कथयति अन्त उदात्त इति मूले सूत्रार्थः द्रष्टव्यः। तवै प्रत्ययान्तस्य अन्तः उदात्तः गतिश्च अनन्तरः प्रकृत्या युगपत् चैतदुभयं स्यात्। उभयम् एतत् कार्यं युगपत् भवति। तवै प्रत्ययान्तस्य अन्तः यः वर्तते सः उदात्तः भवति। अनन्तरः यः गतिः वर्तते सः प्रकृत्या तद्गतस्वरः प्रकृत्या भवति। एतदुभयं कार्यम् अत्र युगपत् भवति इति भावः। सम्यक् ततः प्रकृते किमुक्तं कृत्स्वरापवादः इति मूले तद् गतिकारकोपपदात् कृत् इति यः कृत्स्वरः पठनीयः अस्ति तस्य अयमपवादः भवति इति भावः। अन्त उदात्त व्याख्याता कथयति अस्तु परन्तु ततः अपि पूर्वम् अन्तोदात्त इति व्याख्याता उदाहरणस्य उपस्थापनात् पूर्वं कांश्चन विचारान् कुर्वन् अस्ति तान् पश्यामः। किं कथं पुनः अन्तरेण उदात्तग्रहणम् उदात्तः भवति इति अयमर्थः लभ्यते। नाम उदात्तग्रहणम् अन्तरेण उदात्तग्रहणं विना कथं पुनः अन्तरेण उदात्तग्रहणम् उदात्तो भवति इत्ययमर्थः लभ्यते। नाम उदात्तः भवति इति अर्थः कुतः लभ्यते शृणु कथं लभ्यते इति वदामि। ग्रन्थकारः कथयति प्रकृत्या इति वर्तते कुतः बहुव्रीहौ प्रकृत्या पूर्वपदं तत्रैव अभिसम्बन्धः क्रियते। नाम तत्रैव उदात्ततायाः अभिसम्बन्धः क्रियते इति भावः। अग्रे कथयति अभिसम्बन्धकारणादेव तत्र एवम् उदात्तार्थः प्रकृते लभ्यते इति भावः। अग्रे कथयति तवै प्रत्ययान्तस्य यः प्रकृत्याश्रयः स्वरः प्राप्तः सोऽन्तः भवति इति। सोऽन्तस्य भवति इति सम्यक् स च उदात्तः एव इति युगपद्ग्रहणं पर्यायनिवृत्त्यर्थं। नाम पर्यायेण न भवति परन्तु एकस्मिन् एककालावच्छेदेनैव भवति इति एतस्य निवृत्त्यर्थं प्रकृते युगपद्ग्रहणं कृतं वर्तते इति भावः। अन्वेतवा उ इति इत्यस्ति उदाहरणं। तर्हि प्रकृते अनु इति पूर्वकत्वात् नाम गतिसंज्ञकः अनु अस्ति ततः इ एतस्मात् तवै प्रत्ययः भवति खलु। अनु इ धातोः गुणः यण अन्वे तवै। सम्यक्
उपसर्गश्चाभिवर्जम् इत्यनेन अनु इत्येतस्य आद्युदात्तता वर्तते। समासः अत्र भवति। ततः गतिकारकोपदातुकृत् इत्यनेन सूत्रेण प्रकृतिस्वरः प्राप्तः, परन्तु तस्य बाधं कृत्वा तवै चान्तश्च युगपत् इत्यनेन सूत्रेण अनु इत्यत्र प्रकृतिस्वरः भवति, नाम आद्युदात्तता अस्ति खलु तस्य। तवै इत्यत्र प्रत्ययस्य अन्ते वकारात् परतः यः ऐकारः अस्ति एवं खलु, स च उदात्तः भवति। अतः द्वयमपि उदात्तभूतमेव अत्र भवति एककालावच्छेदेन। अतः प्रकृते प्रथमः अकारः, वै इत्यत्र विद्यमानः च ऐकारः उदात्तः भवति। म्वेता इति एतावति भागे शेषनिघातः भवति, नाम अनुदात्तं पदमेकवर्जम् इत्यनेन। ततः तत्र उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानमपि ण्वे इत्यत्र विद्यमानस्य एकारस्य भवति इति भावः। व्याख्याता कथयति उपसर्गाश्चाभिवर्जम् इति अनुः आद्युदात्तः कृत्स्वरापवादः इत्येष विषयस्तु उक्त एव। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र व्याख्याता इङ्गितं करोति अनिगन्तेञ्चतौ। मूले समग्रं सूत्रं पश्यामश्चेत् अनिगन्ते इति नास्ति खलु, अनिगन्तोञ्चतौ वप्रत्यये। व्याख्यायाम् ईषद् तत्र पाठः दुष्टैव जातः वर्तते, परन्तु द्रष्टव्यम्। तर्हि कथम् अत्र विग्रहः, नाम आदौ पदपरिचयं प्राप्नुमः। अनिगन्तः प्रथमाविभक्तेः एकवचनान्तम्, अञ्चतौ सप्तम्यन्तं, वप्रत्यये इति सप्तमीविभक्तेः एकवचनान्तम्। अञ्चतौ इत्यपि सप्तमीविभक्तेः एकवचनान्तमेव। इक अन्ते यस्य सः इगन्तः, न इगन्तः अनिगन्तः। सम्यक्। बहुव्रीहि गर्भ नञ्तत्पुरुषसमासः अत्र भवति। वकारः प्रत्ययः यस्य सः वप्रत्ययः, तस्मिन् वप्रत्यये इति बहुव्रीहिः अवगन्तव्यः। अत्रापि गतिरनन्तरः इत्येतस्मात् गतिः बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमित्येतत् पदद्वयं च अत्र अनुवर्तते। सम्यक्। सूत्रार्थः द्रष्टव्यः। अनिगन्तः गतिः, नाम तादृशः गतिसंज्ञकः यः इगन्तः न भवति। इगन्ताः बहवः गतयः वर्तन्ते खलु। अनिगन्तः गतिः अर्थात् गतिसंज्ञकः कथयति वप्रत्ययान्ते अञ्चतौ परे, नाम तादृश अञ्चधातुः परतः अपेक्षितः यस्य अन्ते वप्रत्ययः भवेत्। प्रकृत्या तादृशः गतिः प्रकृत्या तिष्ठति इति भावः। सम्यक्। ये पराञ्चस्तान् इति अस्ति। व्याख्याता किं कथयन् अस्ति तदपि पश्यामः। अनिगन्तोञ्चतौ पराञ्च इति। परा इति संज्ञकतां भजते। पराञ्चस्तान् व इत्यनेन वु इति तत्र वकारः अकारः उच्चारणार्थः क्व वप्रत्ययति तत्र उ इत्येव द्रष्टव्यं। नाम प्रकृते परागतिसंज्ञकः भवति। ततः अञ्च इति धातोः क्विन् इति प्रत्ययः, तदेव कथयति व्याख्यातः। ऋत्विक् इत्यादिना ऋत्विक् दध्रिक् स्रग् दिगूषणिकञ्च ऋजुकृञ्चाञ्च ऋत्विक् इत्यादिना क्विनः क्विन् अत्र मम पाठः भ्रष्टः। क्विन् न हल्भूतः, क्विन् स च वकारमात्रं वकारादीनाम् अनुबन्धत्वात् क्षन्तव्यः ककारादीनाम् अनुबन्धत्वात्। एवं ककारस्य
इति संज्ञा भवति। ततश्च नकारः यः अस्ति तस्यापि संज्ञा भवति, उ इति अवशिष्यते। तस्यापि यद्यपि वेरप्रयुक्तस्य इत्यनेन लोपः खलु भवति। कथयति उगितजाम् इति नुं पराशब्दः अद्युदात्तः एवं खलु। अतः प्रकृते नाम अयम् अनिगन्तः वर्तते, गतिसंज्ञकः परा इति प्रत्ययान्तः अञ्चधातुः परतः वर्तते। अतः प्रकृते पराञ्चः नाम अञ्चः नाम अत्र तान् इति बहुवचने अस्ति चेत् पराञ्चः इत्यपि द्वितीया बहुवचनान्ततया अयं प्रयोगः स्यात् इति चिन्तयामि। अतः अत्र परा इति तस्य आद्युदात्तता वर्तते खलु। अतः तदेव प्रकृते पकारात् परतः यः अकारः सः उदात्तः भवति, ततः शेषनिघातः भवति, उदात्तादनुदात्तस्य स्वरितः, अपि च स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन प्रचयः। तदेव अत्रापि समासान्तः कृत्स्वरः प्राप्तः भवति, तत्प्रबाद्य प्रकृते इदं प्रवर्तते इति भावः। अत्र दलकृत्यविचारान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहार्यते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः प्रभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिः हरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च समासस्वरप्रकरणस्यास्य अस्माकं क्रमे एषः नवमः पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।